सूत उवाच इत्थं द्विजाया वददेव दत्तः श्रुत्वा स्वरातुश्चरितं विचित्रम् पप्रच्छ भूयोऽपि तदेव पुण्यं वैयास किं यन्निगृहीत चेताः राजोवाच ब्रह्मन् कालान्तर्कृतं तत्कालीनां कथं भवेत् यत्कौमारे हरिकृतं जगोपौगण्डकेऽर्भकाः तद्ब्रूहि मे महायोगिन् परं कौतूहलं गुरो नूनमेतद्धरेरेव माया भवति नान्यथा वयं धन्यतमालोके गुरोऽपि क्षत्रबन्धवः यत्पिबामो मुहुस्तत्तः पुण्यं कृष्णः कथामृतम् सूत उवाच इत्थं स्म पृष्टः स तु बादरायणिस्तस्मारितानन्तहिताखिलेन्द्रियः कृत्स्रात् पुनर्लब्धबहिर्दृशिः शनैः प्रत्याहतं भागवतोत्तमोत्तमम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे द्वादशोऽध्यायः अथ त्रयोदशोऽध्यायः श्रीशुक उवाच साधुपृष्टं महाभागत्वया भागवतोत्तमं यन्नूतनयसीशस्य शृण्वन्नपि कथां मुहुः सतामयं सारभृतां निसर्ग यदर्थवाणी श्रुतिचेतसामपि प्रतिक्षणं नाप्यवदच्युतस्य यस्त्रिया विटानामिम साधुवार्ता शृणुस्वावहितो राजन् नपि गुह्यं वदामि ते ब्रूयुः स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तथा घवन्दनामृत्य रक्षित्वा वत्सपालकान् सरित्पुलिनमानीय भगवानीनदमब्रवीत् अतोऽतिरम्यं पुलिनं वयस्याः स्वकेलिसम्पन्नमृदुलाच्छवालुकम् स्फुटसरोगन्धहृतालिपत्रिका ध्वनि प्रतिध्वानलसद्रुमाकुलम् अत्र भोक्तव्यमस्माभिर्दिवारूढं क्षुधार्दिताः वत्सः समीपेपः पीत्वा चरन्तु सनकैस्तृणं तथेति पाययित्वार्भा वत्सा नारुध्य साद्वले मुक्त्वा शिक्यानि बुभुजुः समं भगवता मुदा कृष्णस्य विश्वपुरुराजिमण्डलैर्द्रव्याननाफुल्लदृशो रजार्भका सहोपविष्टा विपिने विरेजुसत् छदा यथाम्भोरुहकर्णिकायाः केचित् पुष्पैर्दलैः केचित् पल्लवैरङ्कुरैः फलैः शिग्भिस्त्वग्भिर्दृशिभिश्च बुभुजो कृतभाजनाः सर्वे मिथो दर्शयन्तः स्वस्वभोज्यरुचिं पृथक् हसन्तो हासयन्तश्च आभ्यवज्रहुसहेश्वराः बिभ्रद्वेणुं जठरपटयोः शृङ्गवेत्रे च कक्षे वामे पाणो मसृणकवलं तप्पलान्यङ्गुलीषु तिष्ठन् मध्ये स्वपरिसुहृदो हासयन्नर्मभिस्वहे स्वर्गे लोके मिषति बुभुजे यज्ञभुग्बालकेलिः भारतैवं वत्सपेषु भुञ्जानेष्वच्युतात्मसु वत्सात्वन्तर्वने दूरं विविष्णुतृणलोभिता तान् दृष्ट्वा भयं सन्त्रस्तानूचे कृष्णोऽस्य भीभयं मित्राण्यासान् मा विरम तेहानेष्ये वत्सकानहम्
इत्युक्त्वा द्रीधरे कुञ्ज गह्वरेष्वात्मवत्सकान् विचिन्वन् भगवान् कृष्णः सपाणि कवलो ययो अम्भो जन्मजनिस्तदन्तर्गतो मायार्भकस्ये क्षितुर्द्रष्टुं मञ्जु महित्वमन्यदपि तद्वत्सानितो वत्सपान् नीत्वान्यत्र कुरुद्वहान्तर्दधात् खेवस्थितो यः पुरा दृष्ट्वा घासुरमुक्षणं प्रभवतः प्राप्तः परं विस्मयम् ततो वत्सान् दृष्टेत्य पुलिनेनपि च वत्सपान् उभावपि वने कृष्णो विचिकाय समन्ततः काप्य दृष्ट्वान्तर्विपिने वत्सान् पालांश्च विश्ववेत् सर्वं विधिकृतं कृष्णः सहसावजगामः ततः कृष्णो मुदं कर्तुं तन्मातॄणां च कस्य च उभयायितमात्मानं चक्रे विश्वकृतीश्वरः यावत् वत्सपवत्सकाल्पवकपुर्यावत्कराङ्घ्यादिकं यावद्यष्टिविषाणवेणुदलसिक् यावद्विभूषाम्बरम् यावच्छीलगुणाभिधाकृतिवयो यावद्विहारादिकं सर्वं विष्णुमयं गिरोऽङ्गवदजः सर्वस्वरूपो बभौ स्वयमात्मात्मवो वत्सान् प्रतिवार्यात्मवत्सपैः क्रीडन्नात्मविहारैश्च सर्वात्मा प्राविशद्व्रजम् दत्तवत्सान् पृथं नीत्वा तत्तगोष्ठे निवेश्य सः तत्तदात्मा भवत्राज्ञस्तत्सद्मोपविष्टवान् तन्मातरो वेणुरवत्तरोत्थिता उत्थाप्य दोर्भिः परिरभ्य निर्भरम् स्नेह स्नुतस्तन्यपयः सुधासवम् मत्वा परं ब्रह्म सुतानपाययन् ततो नृपो मर्दनमज्जलेपना लङ्कार रक्षा तिलकाशनादिभिः संलालितः स्वाचरिते प्रहर्षयन् सायं गतो यामयमेन माधवः गावस्ततो गोष्ठमुपेत्य सत्वरम् हुङ्कारघोषः परिहूतसङ्गतान् स्वकान् स्वकान् वत्सतरान् पाययन् मुहुर्लिहन्त्यः स्रवदौधसम्पयः गोगोपीनां मातृतास्मिन् सर्वार्स्नेहर्थिकां विना पुरोवदास्वपि हरेस्तोकता मायया विना व्रजौकसां स्वतोकेषु स्नेहवल्यां वद्मन्वहम् शनैर्निशीमवृद्धे यथा कृष्णे त्वपूर्ववत् इत्थमात्मात्ममात्मानं वत्सपालमिषेण सह पालयन् वत्सपो वर्षं चिक्रीडे वनगोष्ठयोः एकदा चारयन् वत्सान् सरामो वनमाविशत् पञ्चासूत्रियामाशु हायनापूरणैश्वदः ततो विदूराच्चरतो गावो वत्सानुपव्रजम् गोवर्धनाद्रीशिरसि चरन्त्योदशिशुस्तृणम् दृष्ट्वाथ तत्स्नेहवशो स्मृतात्मा स गोव्रजोऽत्यात्मवधुर्गमार्गः द्विपात्ककुद्ग्रीव उदास्य पुच्छो गाङ्गुकृते रास्त्रिपुया जवेन समेत्य गावोधो वत्सान् वत्सवत्योऽप्यपाययन् गिलन्त्य इव चाङ्गानि लिहन्त्य स्वौधसम्पयः गोपास्तद्रोधनायास मोक्ष्यलज्जोरुमन्युना दुर्गाध्वकृच्छतो भेत्य गोवत्स ददृशुः सुतान् तदीक्षणो प्रेमरसाप्लुताशया जातानुरागागतमन्यवोर्भकान् उद्दुह्यदोर्भिः परिरभ्यमूर्ध्नै घ्राणैरवापुः परमाम्बुदं ते ततः प्रवयसो गोपास्तोकाश्लेषसु निर्वृताः पित्राच्छनैरपगतास्तदनुस्मृत्य दुःश्रवः व्रजस्य रामः प्रेमध्येर्
देवी क्षोत्कण्ठ्यमनुक्षणम् मुक्तस्तनेष्व पत्येष्व प्यहेतो विदचिन्तयात् किमेतद्भूतमिव वाशु देवेऽखिलात्मनि रजस्य सात्मनस्तोके स्वपूर्वं प्रेम वर्धते केयं वा कुत आयाता दैवी वा नाद्युतासुरी।